पाहि पाहे, पाहे समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वम् ब्रह्ममयः त्वं सच्चिदानन्द त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो ब्रह्म विज्ञानमयोऽसि सर्वं जगदिदम् तत्

योगिनोऽध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्वरूपं गणादिम् हरि ओम् नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतम् वच्मि सत्यं वच्मि हवत्वम् माम् अववक्तारम् अवस्रोतारम् अवधातारम् अवधातारम् हवानूचामवशिष्यम् हवपश्चात्तात् हव पुरस्तात् हवोत्तरातात् हवदक्षिणातात् अव चोर्धवातात् अव धरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोसी त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसी सर्वं जगदितं तत् जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लयमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वार वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वाम् योगिनोऽध्यायन्ति नित्यम् त्वम् ब्रह्मा त्वम् विष्णुस्त्वम् रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमास्त्वम् ब्रह्मा भूर्भुवस्वरूपम् गणादिम् पूर्वमूश्चार्यवर्णादिम् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारेऽनुरुद्धम् एतत्तवमणुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तिरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः शैषा गणेशविद्यागणकुरुषिः निःसृद्गायत्री छन्दः गणपतिर्देवता ॐ गन् गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कोशधारिणं ह्रदं च वरदं हस्तिर्बिभ्राणम् मूषकध्वजं रक्तं लम्बोदरं शुरुपकर्णकं रक्तवाससं रक्तगन्धाणुदीप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आवर भूतंच श्रष्टादो प्रकृतिए पुरुषात् परम् एवम् ध्यायति यो नित्यं स योगी योबिनां वरह नमो व्रातपतये नमो